सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कदाचित् द्वारकावासिनः तरुणाः वनविहारार्थं गताः। विहारादिकारणतः ते सर्वे पिपासिताः जाताः। जलम् अन्विष्यन्तः ते इतस्ततः अटितवन्तः। तावता कश्चन कूपः दृष्टः। ते सन्तोषेण कूपसमीपं गताः। कूपः गभीरः तु न आसीत्, किन्तु तत्र जलमपि न आसीत्। तैः कूपे कश्चन महाकारकः कृकलासः दृष्टः। आश्चर्यम् अनुभवन्तः ते तं कृकलासं कूपात् उद्धर्तुं प्रयासम् अकुर्वन्। महता प्रयत्नेन अपि ते तम् उद्धर्तुं न शक्तवन्तः। अन्ते ते एतं विषयं कृष्णं निवेदितवन्तः। कृष्णः कूपसमीपम् आगत्य लीलया तं कृपलासं कूपात् उद्धृत्य भूमौ स्थापितवान्। तावता कृकलासः देवरूपं प्राप्य कृष्णं साष्टाङ्गं नमस्कृतवान्। कृष्णः आश्चर्येण तम् अपृच्छत्, आर्य, भवान् कः? कथमेतत् कृकलासरूपं प्राप्तं भवता इति। तदा सः दिव्यपुरुषः अवदत्, अहम् इक्ष्वाकोः पुत्रः, मम नाम नृगः इति। धर्मकार्येषु दानक्रियायां च मम महती आसक्तिः। अतः देवालयनिर्माणं, वापि कूपतडागादिनिर्माणं, वस्त्रधान्यधनादीनां दानम्, उपनयनविवाहादिनिर्वर्तनं च मया बहुधा कृतं। कदाचित् गोदाने निरतः अहं कस्मैचित् दत्तां गाम् एव अन्यस्मै दत्तवान्। आदौ यः तां प्राप्तवान् आसीत् सः एतस्मात् क्रुद्धः। जातम् अपराधं ज्ञात्वा अहं तं क्षमां याचितवान्। बह्वीः धेनूः ददामि, अलं चिन्तया इति वदन् तं सान्त्वयितुं प्रयासं कृतवानहं। किन्तु तस्य कोपः न उपशान्तः। सः क्रोधवशात् शापं दत्तवान्, कृकलासः भव इति। दत्तः शापः प्रतिस्वीकर्तुम् अनर्हः एव। अतः कृकलासत्वप्राप्तिः मम अपरिहार्या जाता। ततः मया शापविमोचनमार्गः प्रार्थितः विनयेन। सः अवदत्, द्वापरयुगे कृष्णस्य करस्य स्पर्शेन तव शापविमुक्तिः भविष्यति इति। अद्य सः पुण्यास्पदीभूतः भवत्करस्पर्शः प्राप्तः मया, तस्मात् शापात् विमुक्तिः जाता इति। ततः सः पुनरपि कृष्णं प्रणम्य दिव्यविमानम् आरुह्य वैकुण्ठलोकं प्रति गतवान्।